अथ श्रीसुब्रह्मण्यत्रिशक्तिस्तोत्रम्। श्रीं सौं शरवणभवः शरचन्द्रायुतप्रभः शशाङ्कशेखरसुतः शचीमाङ्गल्यरक्षकः शतायुष्यप्रदाता च शतकोटिरविप्रभः शचीवल्लभसुप्रीतः शचीनायकपूजितः शचीनाथ चतुर्वक्त्र देवदैत्याभिवन्दितः शचीशार्तिहरश्चैव शम्भुः शम्भूपदेशकः शङ्कर शङ्करप्रीतः शम्याककुसुमप्रियः शङ्कुकर्णमहाकर्ण प्रमुखाद्यभिवन्दितः शचीनाथ सुता प्राणनायकः शक्तिपाणिमान् शङ्खपाणिप्रियः शङ्कोपमशङ्गलसुप्रभः शङ्खघोषप्रियः शङ्खचक्रशूलादिकायुधः शङ्खधाराभिषेकादिप्रियः शङ्करवल्लभः शब्दब्रह्ममयश्चैव शब्दमूलान्तरात्मकः शब्दप्रियः शब्दरूपः शब्दानन्दः शचीस्तुतः शतकोटिप्रविस्तारयोजनायतमन्दिरः शतकोटिरविप्रख्य रत्नसिंहासनान्वितः शतकोटिमहर्षीन्द्रसेवितो भयपार्श्वभूः शतकोटिसुरस्त्रीणां नृत्तसङ्गीतकौतुकः शतकोटीन्द्रदिक्पालहस्तचामरसेवितः शतकोट्याखिलाण्डादि महाब्रह्माण्डनायकः शङ्खपाणिविधिभ्याञ्च पार्श्वयोरुपसेवितः शङ्खपद्मनिधीनाञ्च कोटिभिः परिसेवितः शशाङ्कादित्यकोटिभिः सव्यदक्षिणसेवितः शङ्खपालाद्यष्टनागकोटिभिः परिसेवितः शशाङ्कारपतङ्गादिग्रहनक्षत्रसेवितः शशिभास्करभौमादिग्रहदोषार्तिभञ्जनः शतपत्रद्वयकरः शतपत्रार्चनप्रियः शतपत्रसमा